ॐ श्रौत्रार्हन्ति जनिर्गुण्यैर्महर्षिभिर्हरदिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्ययाथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कृदन्ते कृत्यप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र षष्ठः पाठः गतपाठः प्रवृत्तः। अत्र आदौ तावत् तत्र एतिस्तुषास् ऋदृजुषः क्यप् इति यः क्यप् पठितः तत्प्रसङ्गे एव वार्तिकं पठितम् आङ् पूर्वादञ्जयः संज्ञायामुपसङ्ख्यानम् इति। तत्र अञ्जु व्यक्तिमृक्षणादिषु इति धातोः बाहुल्कात् करणे क्यप् भवति इत्युक्तम्। अनिजतामिति न लोपे सति आज्यम् इति रूपं सिद्धं भवति इत्युक्तम्। ततः सूत्रम् अग्रे अस्माभिः पठितं ऋदुपदाच्च क्लुपिच्युतेः इति। तत्र ऋतुपदात् अपि क्यप् इति प्रत्ययः भवति, परन्तु क्लुप् अपि च च्रुत् इति धातुं वर्जयित्वा वृत्यं वृद्ध्यम् इति रूपं साधितं। क्लुपिच्रुत्योस्तु कल्प्यं चर्त्यम् इति रूपद्वयम् एव तत्र भवति। तपरकरणं किम् इति तत्र पृष्टमिति चेत् दीर्घान्तात् दीर्घोपदः न भवति, कृत इत्येतस्य कीर्त्यम् इति भवति। तत्र उक्तम् अनित्यण्यन्तात् अनित्यण्यन्ताः चुरादयः इति णिजभावे ण्यदेव भवति इति तत्र उक्तम्। तत्र णिजभावे ण्यत् णिजन्तात् तु यदेव भवति इत्युक्तं। तत्सर्वम् अस्माभिः विस्तरेण विचारितं। ततश्च परम् ईचखनः इति सूत्रम् अस्माभिः पठितम्। खनु अवधारणे इति धातोः क्यपि परतः ईत्वान्तादेशः भवति इति सूत्रस्य अर्थः दृष्टः। खेयम् इति रूपं तत्र अस्माभिः साधितं। ततः इचखनः इत्येव तत्र भाष्ये प्रतिपादितम् अस्ति, अतः तदेव तत्र सुपाठः इत्युक्तं, सुपठः इत्युक्तं। नाम मात्रागौरवं न कर्तव्यम्। इचखनः इति उक्ते सत्यपि सिद्ध्यति सर्वम् इति। तदनन्तरं भ्रियो संज्ञायामिति सूत्रम् अस्माभिः पठितं। भ्रियति धातोः क्यप् भवति संज्ञायां गम्यमानायां भृत्याः कर्मकराः इति उदाहरणं साधितं। भर्तव्याः इति तस्य अर्थः दृष्टः। ततः उक्तं क्रियाशब्दः अयं न तु संज्ञा समश्च बहुलं सम्भृत्याः इति पठितम्। ततः सम्भार्याः इति वार्तिकं पठितमस्माभिः। समश्च बहुलं सम् एतस्मात् परतः बहुलम् अयं क्यप् भवति, अतः सम्भृत्याः इति क्यपि भवति, सम्भार्यः इति ण्यदपि भवति इति। तत्र उक्तम् असंज्ञायामेव विकल्पार्थमिदं वार्तिकं। नाम बहुलद्वारा तत्र विकल्पमेव स्वीक्रियते असंज्ञायां गम्यमानायां। भार्या नाम क्षत्रियाः इत्यत्र संज्ञा भवति इति कृत्वा क्यब् न भवति इत्युक्तम्। ततः कथं भार्या वधूः इति प्रयोगः सिद्ध्यति। इह हि संज्ञायां समजनिषदिति क्यपाभाव्यम् इति रूपं साधितं। संज्ञापरिदासस्तु पुंसि चरितार्थः, नाम भार्याः नाम क्षत्रियाः इत्यत्र चरितार्थः। सत्यं विभर्तेर्भृ इति दीर्घान्तात् क्रयादेर्वा ण्यत् इति पठितम्। क्यप् तु भरतेरेव तदनुबन्धकग्रहणे न अतदनुबन्धकस्य इति परिभाषया।
तदनन्तरं मृजेर्विभाषा इति सूत्रं पठितं। मृजेः क्यब्वा स्यात् इति अर्थः अस्माभिः पठितः। पक्षे णित् भवति इत्यपि पठितं। मृजः इति साधितं। ततः चजोः कुघिण्यतोः इति सूत्रं पठितं। चस्य जस्य च कुत्वं स्यात् घिति ण्यति च प्रत्यये परतः इति सूत्रस्य अर्थः दृष्टः। निष्ठायामनिडिति वक्तव्यम् इति च अत्र वार्तिकं पठितं। तेनयः न गर्ज्यम् इति। मृजेर्वृद्धिः मार्ग्यः इति नाम मृजेर्विभाषा इत्येतस्य विकल्पपक्षे इदम् उदाहरणं तत्र दृष्टम् अस्माभिः। एवं खलु, नाम णितः पक्षे वृद्धौ सत्यां मार्ग्यः इति उदाहरणं चजौः कुघिण्यतोः इत्यनेन कुत्वे च सति दृष्टम् इति भावः। ततः न्यङ्क्वादीनां च इति सूत्रं पठितं। सूत्रस्य अर्थः दृष्टः कुत्वं स्यात्। तत्र न्यङ्कु इत्यादिगणे कुत्वं भवेत् इति तत्र उक्तं। नावञ्चेः नाम नौ उपपदे अञ्च धातोः उप्रत्ययः भवति। अतः अञ्च इत्यत्र यः चकारः तस्य कुत्वम् अनेन सूत्रेण विहितम्। अतः न्यङ्कुः इति रूपं तत्र अस्माभिः साधितं। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। मृजेर्विभाषा क्यपक्षे उदाहरति मृज इति कित्वान्गुणः। चजोः कुघिण्यतोः कु इति अविभक्तिको निर्देशः। चजोर्घिण्यतोश्च यथा सङ्ख्यन्तु न तेन रक्तं रागात् इति घञ्चस्य कुत्वनिर्देशात् इति। अयं षष्ठः पाठः तत्र कृदन्ते कृत्यप्रकरणस्य अस्माकं क्रमेण प्रवृत्तः अभूत्। अधुना तावत् कृदन्ते कृत्यप्रकरणस्यास्य सप्तमः पाठः अस्मत्क्रमे आरब्धो भवति। तत्र सूत्रम् अग्रे पठनीयमस्ति। व्याख्याता सूत्रं प्रति इङ्गितं करोति। राजसूय मूले पश्यामश्चेत् राजसूयसूर्यमृषोद्यरुच्यकुप्यकृष्टपच्याव्यथ्याः इति भवति सूत्रं। समीचीनं। सूत्रे एकमेव पदं भवति। प्रथमाविभक्तेः बहुवचनान्तं पदमिदं भवति। विग्रहः द्रष्टव्यः। तत्र राजसूयश्च सूर्यश्च मृषोद्यश्च रुच्यश्च कुप्यञ्च कृष्टपच्यश्च अव्यथ्यश्च राजसूयसूर्यमृषोद्यरुच्यकुप्यकृष्टपच्याव्यथ्याः इतरेतरयोगद्वन्द्वसमासः भवति। एतिस्तुषा सुहृदृजुषः क्यप् इत्यस्मात् सूत्रात् क्यप् इत्यनुवर्तते। धातोः प्रत्ययः परश्च एते च अत्र अनुवर्तन्ते। तत्र मूले उच्यते एते सप्त क्यवन्ताः निपात्यन्ते। इति विशेषः अस्ति। ततः कथयति अग्रे व्याख्याता राज्ञेति मूले पश्यन्तु। राज्ञा सोतव्यः अभिषवद्वारा निष्पादयितव्यः। एवं खलु। कः राजसूयः। व्याख्याता कथयति क्षत्रियेण इत्यर्थः। राज्ञा नाम क्षत्रियेण इत्यर्थः। सोतव्यः अभिषवद्वारा अभिषवेति। व्याख्याता कथयति ग्रावभी रसनिष्पत्त्यर्थं सोमलतानां कुट्टनम् अभिषवः।
एवं खलु। ग्रावन् इति नकारान्तः शब्दः पाषाणार्थे वा प्रस्तरः अथवा पर्वतः इत्यादयः अर्थाः तत्र दृश्यन्ते। तर्हि किमुच्यते? मूले किमुक्तं? राजा सोतव्यः अभिशवद्वारा निष्पादयितव्यः। केन? राज्ञा। तत्र अभिशवेति इत्यत्र कथयति व्याख्याता ग्रावभिः प्रस्तरैः रसनिष्पत्त्यर्थं सोमलतानां कुट्टनं, सोमलतानां कुट्टनं कुर्मः खलु। रसः निर्गतः स्यात्, रसः प्राप्तः स्यात्, सः अभिशवः उच्यते। तत् प्रणाडिकया निष्पादः, तत् प्रणाडिकया निष्पादः। निष्पादः इति नास्ति, निष्पादयितव्यः। भ्रमवशात् तत्र अर्धविरामः जातः, तत्र डैश् अपेक्षितमासीत् वस्तुतः। तत् प्रणाडिकया निष्पादयितव्यः यज्ञविशेषः राजसूयः इत्यन्वयः। तत्र शब्दकल्पद्रुमादिषु माघदेन प्रमाणेन यक्षप्रस्थस्तु संस्मृतः इति पुराणादीनाम् उदाहरणं प्रदाय उच्यते। न प्रणाडिका इति प्रस्थविशेषस्य नाम भवति। प्रस्थविशेषः नाम पात्रविशेषः। येन प्रकृते किमुच्यमानमस्ति? ग्रावाभिः रसनिष्पत्त्यर्थं सोमलतानां कुट्टनम् अभिशवः इति भवति। अभिशवे एवं खलु। अभिशवार्थकः अत्र धातुः भवति खलु। एवं शून्य अभिशवे इति भवति। तस्य धात्वादेशः स इति कृत्वा सु इति अवशिष्यते। ततः क्यपि सति राजन् इति उपपदे सति क्यपि च सति राजसूय इति रूपं सिद्धं भवति। स अर्थः उच्यमानः अस्ति। नाम सोमलतानां कुट्टनम् अभिशवः भवति। तत् प्रणाडिकया निष्पादयितव्यः यज्ञविशेषः राजसूयः भवति इति उच्यते। अग्रे कथयति यद्वेति, मूले उक्तं खलु। यद्वा लतात्मकः सोमः राजा सः सूयते कण्ड्यते अत्र इति अधिकरणे क्यप् निपातनात् दीर्घः। अधिकरणे क्यप् भवति, निपातनात् च दीर्घः भवति इति भावः। व्याख्याता कथयति लताविशेषात्मकः सोमः राजशब्देन विवक्षितः। एवं खलु। लतात्मकः सोमः राजा, राजशब्देन, राजनिति शब्देन अत्र विवक्षितः वर्तते। राजानं क्रीणाति इत्यादौ तथा प्रसिद्धेः नाम तथा प्रयोगाः सन्ति। सोमस्य कृते राजन् शब्दस्य व्यवहारः अस्ति। सः राजा सूयते, अभिषूयते, मूले उक्तं खलु। स सूयते यज्ञविशेषे इति व्युत्पत्त्या राजसूयेत्यन्वयः इति। एवं खलु। मूले उक्तं खलु। स सूयते, कण्ड्यते, कडिभेदने धातुः भवति, तदेव कुट्यते, कुट्टनं क्रियते। एवं खलु। कण्ड्यते अत्र अधिकरणे क्यपु इति मूले उक्तं खलु। व्याख्याता च कथयन्नस्ति कर्तरीकृत् इत्यधिकारात् कथम् अधिकरणव्युत्पत्तिः इत्यत आह अधिकरणे क्यबिति। परन्तु कर्तरीकृत् एव न, कृत्तसंज्ञा तु अस्ति, परन्तु कृत्सु अपि अस्य कृत्यत्वं वर्तते न वा? कृत्स्वपि अस्य कृत्यत्वम् अस्ति इति कृत्वा कृत्याश्च भावकर्मणोः विहिताः। भावकर्मणोः विहितत्वात् प्रकृते अधिकरणे कथं प्रत्ययः स्यात् इति चेत् निपातनाद् एव अधिकरणे अपि अत्र प्रत्ययः अवगन्तव्यः इति उच्यमानं वर्तते। तदेव व्याख्याता अग्रे कथयन्नस्ति कुत इत्यत आह निपातनादिति। शुञ् इति धातुः अत्र
एवं खलु कथयति ननु श्रूय क्यपि कथं दीर्घः अकृतसार्वधातुकयोर्दीर्घः इत्यस्य कृत्यप्रवृत्तेः कृति अप्रवृत्तेः एवम् अवगन्तव्यं कृति अप्रवृत्तेः इत्यतः आह निपातनात् दीर्घः निपातनात् इति उभयत्र अन्वेति एवं खलु निपातनादेव अधिकरणे अपि यत्र प्रत्ययः भवति किञ्च निपातनसामर्थ्यादेव अत्र दीर्घः गृह्यते यदि यत्र शुञ् अभिषवे इति धातुः स्वीक्रियते शुञ् अभिषवे इति ह्रस्व उकारान्तः एव सत्यं सत्यं दीर्घः ऊकारान्तस्तु मया यः पूर्वम् उक्तः सः न सः तु शूप्रेरणे प्रसवे नैव शूप्रेरणे इति अस्ति अतः ह्रस्वः एव अत्र वर्तते अतः निपातनवशादेव अत्र दीर्घः वक्तव्यः शुञ् इति धातोः एवं खलु ततः कथयति उत्वमिति उत्वविषयः मूले कोक्तः कर्तरि निपातनात् उत्वं तत्तु कर्तरि निपातनात् उत्वमिति तु सूर्यशब्दविषये वदन्नस्ति व्याख्याता निपातनात् इति उभयत्रापि अन्वेति इति अभिशूय इत्यत्र विषयः सम्पन्नः एवं खलु इति राजसूय इति शब्दसन्दर्भे विशेषः अस्माभिः दृष्टः अयं शब्दः राजसूय इति एष शब्दः तद् यागार्थे उच्यते नाम यागविशेषवाचकः इति भावः समीचीनम् इदानीम् अग्रे सूर्यशब्दविषये अस्माभिः द्रष्टव्यं वर्तते तदर्थं कथयति मूले आम् ततः पूर्वं कश्चन विशेषः इतोपि उक्तः राजसूयशब्दविषये इतोपि उक्तः खलु अर्धर्चादिः इति अर्धर्चादिगणे अयं शब्दः अन्तर्भाव्यते अतः अर्धर्चादयः पुंसि च अर्धर्चादिगणे पठिताः शब्दाः उभयलिङ्गिनः भवन्ति पुल्लिङ्गे अपि भवन्ति नपुंसकलिङ्गे अपि भवन्ति अतः राजसूयः राजसूयम् इति भवति अर्धर्चादिः एतदनन्तरं पूर्णविरामः अपेक्षितः स च मूले स्थापनीयः सूर्यशब्द राजसूय सूर्य द्वितीयः सूर्य इति शब्दः अस्ति खलु तद्विषये उच्यते अधुना किं कथयति मूले सरत्याकाशे सूर्यः आकाशे यः सरति सः सूर्यः सरति नाम सृगतौ गतिं करोति यः सः सूर्यः भवति एवं खलु ततः कर्तरि क्यपु इत्यस्ति नाम प्रकृतसूत्रद्वारा एव निपातनात् कर्तरि क्यप प्रत्ययः विधीयते निपातनादेव वक्तव्यं यतः अन्यथा कृत्यस्य अस्य भावकर्मणोः इत्यनेन कर्तरि प्रवृत्तिः न स्यात् कथयति निपातनात् उत्वं व्याख्याता कथयति निपातनात् उत्वं नाम तत्र सृ इति धातुः भवति खलु सृ क्यप् सृ य निपातनात् उत्वं भवति कस्य ऋ इति वर्णस्य स्थाने स च रपरसन् प्रवर्तते सुर् य समीचीनं सुर् य इत्यवस्थायां हलिच इत्यनेन दीर्घः भवति तद् व्याख्याता कथयति तस्य रपरत्वे हलिच इति दीर्घः इत्यपि बोध्यं सूर्य इति शब्दः सिद्धः भवति क्यबन्तः एवं खलु प्रकारान्तरेणापि अत्र रूपसिद्धिः उक्ता किं
यद्वा षु प्रेरणे तुदादिः अथवा भिन्नः धातुः अत्र स्वीकर्तव्यः षु प्रेरणे इति धात्वादेशस्य इत्यनेन सु इति अवशिष्यते सम्यक् कथयति सुवति कर्मणि लोकं प्रेरयति सुवति अर्थात् कर्मणि लोकं प्रेरयति कः सूर्यः क्यप् भवति क्यपः रुट् क्यपः अत्र रूडागमः अपि निपातनीयः तर्हि यदि षु धातुः अत्र ग्राह्यः तर्हि रुटि सति तु सु ऋ य रुटः टकारस्य इति संज्ञा भविष्यति उकारः उच्चारणार्थः ग्राह्यः अतः सूर्य सूर्या इति रूपं तत्र सिद्धं भविष्यति इति प्रकारान्तरेणापि सूत्रे पठितस्य द्वितीयस्य सूर्य इति शब्दस्य सिद्धिः अत्र ग्रन्थकारेण दर्शिता समीचीनम् ततः अग्रे कथयति अग्रे सूत्रे कः शब्दः दृश्यते मृषोद्या इत्यस्ति एवं खलु तत्र मूले कथयति किं मृषोपपदात् नाम मृष इति उपपदात् वदेः कर्मणि नित्यं क्यप् मृष इति उपपदे सति तत्र वद् इति धातोः नित्यतया क्यप् भवति मृष इति स्यात् वा मृषा इति स्यात् वा मृषा इति अस्ति यतः मृषोपपदात् इत्यत्र मृषा उपपदात् इति गुणत्वेन मृषा इति आकारान्तस्यापि ग्रहणं भवितुमर्हति अकारान्तस्यापि ग्रहणं भवितुमर्हति परन्तु मिथ्यादि अर्थे मृषा इति आकारान्तशब्दः प्रसिद्धः एवं किल कथयति मृषोपपदात् वदेः कर्मणि नित्यं क्यप् नाम वदधातोः कर्मणि नित्यतया क्यप् भवति इति भावः एवं खलु मृषा वद् या सम्प्रसारणं व्याख्याता कथयति क्यपि वचि स्वपीयजादीनाम् इति सम्प्रसारणम् अतः मृषो तद् सम्प्रसारणं पूर्वरूपं च मृष उद् य मृषोद्य मृषा उद् य गुणे कृते सति मृषोद्य इति सिद्ध्यति कथयति विशेष्य निघ्नोऽयम् उच्छ्राय सौन्दर्यगुणाः मृषोद्याः अयं काव्यप्रयोगः भवति उदाहृत्य प्रदर्शयन् अस्ति ग्रन्थकारः उच्छ्राय सौन्दर्यगुणाः मृषोद्याः नाम मिथ्यावचनभूताः वर्तन्ते एते उच्छ्राय सौन्दर्यगुणाः ये कविना उद्धृताः वर्तन्ते काव्ये अथवा लिखिताः वर्तन्ते इति अथवा ये गुणाः एते वर्तन्ते मृषोद्याः वर्तन्ते नाम मिथ्यावाक्यभूताः वर्तन्ते मृषोद्यं नाम मिथ्यावाक्यं मिथ्यावचनत्वं परन्तु विशेषनिघ्नत्वं भजन्ते उच्छ्राय सौन्दर्यगुणाः मृषोद्याः भवन्ति एवं स्त्रीलिङ्गे अस्ति चेत् मृषोद्या नपुंसकलिङ्गे अस्ति मृषोद्यम् इति अवगन्तव्यम् अग्रे सूत्रे रुच्य इति शब्दः भवति तत्र कथयति रोचतेः रुच्यः मूले अस्ति खलु रोचतेः व्याख्याता कथयति रोचतेः नाम रुचधातोः क्यपि रुच्यम् इति रूपम् इत्यर्थः इत्यस्ति इति रुच्यशब्दः सिद्धः भवति अग्रे शब्दः दृश्यते कुप्यः कथयति गुपेः आदेः कत्वं च संज्ञायाम् कुप्यशब्दविषये इदम् उच्यमानं वर्तते व्याख्याता गुपधातोः क्यप्
प्रकृतेः आदिवर्णस्य ककारश्च संज्ञायां निपात्यते इत्यर्थः। गकारस्य स्थाने ककारः भवति कुप् या कुप्य। कथयति सवर्णरजतभिन्नं धनं कुप्यमिति ज्ञेयं। सुवर्णरजतभिन्नं यद्धनं भवति तत् कुप्यम् इति भवति। तथा च हेमरूपे कृताकृते इत्युक्त्वा अमरः आह ताभ्यां तदन्यत्तत् कुप्यम् इति। तथा व्यवहारः वर्तते, किञ्च कोशः अपि एतादृशे अर्थे प्रमाणभूतः भवति इति भावः। गुपधातोः क्यपि सति कत्वञ्च संज्ञायामत्र भवति, तद् कुप्यम् इति रूपं सिद्धं भवति। तदेव मूले उक्तमेव, सुवर्णरजतभिन्नं धनं कुप्यम्। गोप्यम् अन्यत्, गोप्यं तु अन्यत् भवति इति भावः। तत्र क्यप् न भवति, तत्र भिन्नः प्रत्ययः भवति। सम्यक्। ततः कुप्यशब्दानन्तरं कृष्टपच्याः इति शब्दः भवति सूत्रे। कृष्टपच्याः तत्र कथयति ग्रन्थकारः, किं कृष्टे स्वयमेव पच्यन्ते कृष्टपच्याः। व्याख्याता कथयन्ति, कृष्टप्रदेशे ये स्वयं पच्यन्ते फलन्ति ते कृष्टपच्याः इत्यर्थः। एवं खलु। कृष्टप्रदेशविशेषः, कृष्टं क्षेत्रं भवति खलु। कृष्टं नाम यत्र कर्षणं कृतं भवति। अतः तादृशे क्षेत्रे स्वयमेव पच्यन्ते ते कृष्टपच्याः व्रीहयः इति भावः। एवं खलु। अग्रे उच्यते कर्मकर्तरि इति व्याख्याता कथयति, अत्र कर्मकर्तरि क्यप् प्रत्ययः। एवं खलु। व्रीहयः कर्मभूताः, अतः तेषां कर्तृत्वेन विवक्षायां कर्मकर्तरि अयं प्रत्ययः अत्र निपात्यते इति भावः। अग्रे उच्यते, व्याख्याता कथयति निपातनात् इति भावः, नाम कर्मकर्तरि क्यप् अत्र निपातनात् भवति। शुद्धेत्विति नाम शुद्धे नाम मुख्यकर्मणि। व्याख्याता कथयति मुख्यकर्मणि तु नियति उपधा वृद्धौ। तत्र मूले कथयति शुद्धे तु कर्मणि कृष्टपाक्याः। किं कथयति, शुद्धे इति मुख्यकर्मणि तु नियति उपधः वृद्धौ चजोः कुघ्नितोः इति कृष्टपाक्येति रूपमित्यर्थः। सम्यक्। इति कृष्टपच्यशब्दविषये विशेषः दृष्टः। एवं खलु। अग्रे अस्ति अव्यथ्यशब्दः, अन्तिमः शब्दः सूत्रस्य। कः अव्यथ्यः? तत्र कथयति न व्यथ्यते अव्यथ्यः इत्युच्यते। न व्यथते अव्यथ्यः इति उच्यमानमस्ति। व्याख्याता कथयति अत्र निपातनात् कर्तरि क्यप् इति भावः। एवं खलु। कर्तरि क्यप् प्रत्ययः अत्र निपात्यते। व्यथ धातुः च अत्र वर्तते। यः व्यथितः न भवति सः अव्यथ्यः इति भावः इति उच्यते। समीचीनम्। इति अयं कश्चन विशेषः एतत् सूत्रगतः भवति। अग्रे पश्यामः। तत्र अग्रिमं सूत्रं भवति भिद्यौ द्यौ नदे। व्याख्यात्रापि समग्रं सूत्रं पठ्यते। प्रकृते भिद्यौ द्यौ इति प्रथमाविभक्तेः द्विवचनान्तं भवति। भिद्यश्च उद्ध्यश्च
भिद्योध्यौ इतरेतरयोगद्वन्द्वः भवति। नदे इति सप्तम्यन्तं पदं भवति। एतिस्तुषा स्मृदुरुजुषः क्यप् इत्यतः क्यप् इत्यनुवर्तते। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। समीचीनम्। किं कथयति मौले? भिदेरुज्झेश्च क्यप्। एवं खलु? भिदेः उज्झेश्च इति उच्यमानं वर्तते। भिदधातुः अपि च उज्झ इति यः धातुः, तस्मात् क्यप् प्रत्ययः भिद्यशब्दे उद्ध्यशब्दे च निपात्यते इति भावः। एवं खलु? व्याख्याता कथयति नदविशेषे कर्तरि निपात्यते इति शेषः। नदविशेषे, नदः नाम तद् नदीविशेषः। एवं खलु? तर्हि किं किं निपात्यते तदुच्यते खलु? मूले किमुच्यते? उज्झेर्धत्वञ्च। उज्झ इति धातोः क्यप् खलु? अतः उज्झ इत्यत्र यः झकारः, तस्य झकारस्य स्थाने धत्वम् अपि निपात्यते। एवं खलु? अतः तत्र उद्ध इति भवति। अपि च झकारः यः अस्ति, झकारोऽपि अस्ति खलु? क्षन्तव्य, उज्झेर्धत्वं, झकारस्थाने धकारः निपात्यते। एवं खलु? भिनत्तिकूलं भिद्यः इति एकः शब्दः साध्यते। एवं खलु? कः सः? नदः। नाम यः नदः नाम बृहती नदी या वर्तते, कूलं तटप्रदेशविशेषं विदारयति। भिदिर्छेदनं, तस्य छेदनं करोति। एवं खलु? तादृशः अयं नदः भिद्यः वर्तते इति। उज्झति उदकम् उद्ध्यः इति च वर्तते। एवं खलु? तर्हि प्रकृते झकारस्य धकारादेशः तु भवत्येव। एवं खलु? परन्तु उज्झ इत्यत्र यः जकारः अस्ति, तस्य स्थाने अपि दकारः भवेत्। अतः उद्ध्य इति खलु शब्दः साध्यमानः अस्ति अस्माभिः। उद्ध्य नाम क्यबन्तः उद्ध्य इति शब्दः अत्र निपात्यमानः वर्तते। उद्यः इत्यत्र तु आदौ दकारः श्रूयते, तदनन्तरं धकारः श्रूयते। एवं खलु? वस्तुतः अयं धातुः दकारोपधः अस्ति इति अस्माभिः पूर्वं पठितम्। औज्झिझत् इत्यादिरूपाणां साधनवेलायाम् उद्झ एव अयं धातुः वस्तुतः भवति। तदनन्तरं जष्टुद्वारा जकारस्य स्थाने झकारः लभ्यते, दकारस्य स्थाने जकारः लभ्यते। अतः उज्झ इति कथयामः। अतः दकारः एव, दोपदः एव अयं स्वाभाव्येन वर्तते। तथा चेत् दकारस्तु अस्ति एव, झकारस्य स्थाने धकारः विधीयते। उद्ध या उद्ध्य इति रूपं तत्र सिद्धं भवति। उज्झति उदकम् उद्ध्यः कः? नदः एव इति भावः। नाम जलम् उत्क्षिप्य बहिः प्रसारयति तटेषु, सः नदः उद्ध्यः नदः भवति इति भावः। उज्झति उदकम् उद्ध्यः इति विशेषः अस्ति। समीचीनम्। ततः अग्रे दलकृत्यं प्रस्तौति ग्रन्थकारः। नदे किं भेत्ता उज्झिता। नदार्थः यदि नास्ति तर्हि तु यथा यथं कर्तरादिषु त्रिच्
भिदधातोः त्रिचि सति भेत्ता इति सिद्ध्यति। उज्जधातोः त्रिचि सति उज्झिता इति च रूपं सिद्धं भवति। सम्यक्। इति अयं विशेषः अस्मिन् निपातने अत्र भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। सूत्रं भवति पुष्यसिद्ध्यौ नक्षत्रे इति। अत्र पुष्यसिद्ध्यौ इति प्रथमाविभक्तेः द्विवचनान्तम् एकं पदं, नक्षत्रे इति सप्तम्यन्तं च पदान्तरं भवति। सम्यक्। अत्र पुष्यश्च सिद्ध्यश्च एवं विग्रहः क्रियते, इतरेतरयोगद्वन्द्वः भवति। एतिस्तुषा सुरुदृशः क्यपितितः क्यपित्यनुवर्तते धातोः प्रत्ययः परश्चैते च अनुवृत्तयः अत्र लभ्यन्ते। एवं खलु। मूले कथयति अधिकरणे क्यब् निपात्यते। व्याख्याता कथयति निपात्यते इति शेषः। व्याख्याता कथयति निपात्येते, निपात्यते इति न, निपात्येते इति शेषः। पुष्यसिद्ध्यौ इति द्वौ शब्दौ निपात्येते इति भावः। कथयति नक्षत्रविशेषे गम्ये इत्यर्थः, नक्षत्रार्थे गम्यमाने। एवं खलु। अधिकरणे क्यब् निपात्यते, मूले तु किमुक्तम्, अधिकरणे अत्र क्यब् निपात्यते इति भावः। पुष्यन्ति अस्मिन् अर्थाः पुष्यः। एवं खलु। पुष धातुः भवति, अस्मात् धातोः क्यपि सति पुष्यति शब्दः सिद्धः भवति। पुष्यन्ति अस्मिन् अर्थाः, न पुष्टाः भवन्ति यस्मिन् अर्थाः, सर्वे पदार्थाः वा। एवं खलु। तद् नक्षत्रं पुष्यं नक्षत्रं भवति इति भावः। सिद्ध्यन्ति अस्मिन् सिद्ध्यः, यस्मिन् कार्याणि सिद्ध्यन्ति तादृशमिदं नक्षत्रं सिद्ध्यनक्षत्रं भवति इति भावः। अतः प्रकृते अपि तत्र क्यपः निपातनम् अवगन्तव्यम् इति एतावानेव विशेषः अस्मिन् सूत्रे भवति। ततः अग्रिमं सूत्रं वयम् अधुना पठामः। व्याख्याता कथयति विपूय, मूले पश्यामश्चेत् विपूय विनीय जित्या मुञ्जकल्कहलिषु इति। विपूय विनीय विपूय विनीय जित्याः इति प्रथमं पदं भवति, प्रथमाविभक्तेः बहुवचनान्तं। मुञ्जकल्कहलिषु इति सप्तम्यन्तं, सप्तमीविभक्तेः बहुवचनान्तं भवति। एवं खलु। तत्र विपूयश्च विनीयश्च जित्यश्च कथयन्नेव अस्ति। विपूय विनीय जित्य, अस्तु, अर्थं कथयन् अस्ति। आदौ वयं विग्रहादिकं वदामः। विपूयश्च विनीयश्च जित्यश्च विपूय विनीय जित्याः इतरेतरयोगद्वन्द्वः भवति। मुञ्जश्च कल्कश्च हलिश्च मुञ्जकल्कहलयः तेषु मुञ्जकल्कहलिषु सप्तमीविभक्तेः बहुवचनान्तं च इदं रूपं भवति। एतिस्तुषा ऋदृशः क्यपितितः क्यपित्यनुवर्तते धातोः प्रत्ययः परश्च इति च एते च अधिकाराः अत्र लभ्यन्ते। व्याख्याता कथयति विपूय विनीय जित्या एते यथाक्रमं, नाम यथासङ्ख्यमनुदेशसमानमिति प्रवर्तते, यथासङ्ख्यविधिः प्रवर्तते। एते यथाक्रमं मुञ्जकल्कहलिषु क्यबन्ताः निपात्यन्ते।
क्यबन्ताः एते अत्र नाम क्यबन्तानाम् येषां प्रकृते निपातनं भवति इति भावः। एवं खलु मुञ्जकल्कहलयः एते अर्थाः वर्तन्ते। मुञ्जकल्क अपि च हलिः एषु अर्थेषु पुञ्जि एते क्यबन्ताः निपात्यन्ते। अस्तु, उदाहरणानि पश्यामः। तदाह पुङ् इत्यादिना मूले उक्तं खलु, किमुक्तं? पुञ्जिभ्यः क्यप्, एवं खलु। पुङ् धातुः, णीङ् धातुः, जि धातुः, एते सर्वे धातवः अस्माभिः पठिताः। व्याख्याता कथयति न्यादिसाहचर्यात् भौवादिकस्य एव पूधातोर्ग्रहणमिति भावः। अस्तु, कल्कः शोधद्रव्यं, शोधकद्रव्यं। कल्को नाम शोधकद्रव्यं। ततः पूर्वमपि मुञ्ज इति शब्दः अस्ति खलु, तद्विषये अपि द्रष्टव्यं। विपूयो मुञ्जः इति कोऽर्थः उच्यते? रज्ज्वादिकरणाय शोधयितव्यः इत्यर्थः इति। एवं खलु। मुञ्जः नाम तृणविशेषः, तेन रज्जुनिर्माणं कर्तव्यं वर्तते। अतः तदर्थं तस्य शोधनं कर्तव्यं। नाम तत्र अनपेक्षितः कश्चन पदार्थविशेषः अन्यत् तुषकेशादिकं यद् वर्तते तत् पृथक् कर्तव्यं। सम्यक्तया निर्विघ्नम् उत्तमतया च रज्जुनिर्माणं यथा स्यात् तदर्थम्। अतः अयं मुञ्जः विपूयः वर्तते अथवा विपूयः अस्ति इति तत्र प्रयोगः क्रियते। समीचीनं। ततः अग्रे विनीयः कल्कः। कल्कविषये कथयन्नेव अस्ति। शोधकद्रव्यं व्याख्याता कथयति पिष्ट औषधविशेषः इत्यर्थः। पिष्टः औषधविशेषः इत्यर्थः। नाम औषधस्य पिष्टकम् इदं वर्तते। अत्र मी उपसर्गपूर्वकात् णीयप्रापणिधातोः क्यपि सति विनीय इति धातुः सिद्धः इति शब्दः सिद्धः भवति। विनीयः कल्कः, कल्कस्य अर्थः च उक्तः एव अस्ति, उच्यमानः एव अस्ति। व्याख्यात्रा च शोधकद्रव्यमिति उच्यमानमस्ति। मूले तु कथयति पिष्टः औषधविशेषः इत्यर्थः। तस्य विनीयः इत्येतस्य अयमर्थः भवति इति भावः। अपि च उच्यते पापमिति वा, पापम् इत्यपि अर्थः भवति। विनीयः इत्येतस्य इति कथयति। व्याख्याति पापमिति कल्कशब्दस्य शोधनीये पापेऽपि प्रसिद्धत्वादिति भावः। शोधनीये तत्र शोधनीयं नाम पापं जातं वर्तते, अतः पापस्य इदानीं शोधनं कर्तव्यं। शोधनं नाम किं? पुनः पापं न कुर्याम् इति एतादृशी बुद्धिः कर्तव्या इति भावः। एवं किल। ततः अग्रे उच्यते व्याख्याता कथयति हलिशब्दस्य विवरणं कृष्टसमीकरणार्थमिति। मूले आदौ कथयति खलु जित्यो हलिः, तृतीयशब्दः अस्ति खलु मूले जित्य इति। जित्यः हलिः, अत्र जि इति धातोः क्यपि सति तुकि च सति जित्य इति शब्दः सिद्धः भवति। एवं खलु। तत्र कथयति बलेन क्रष्टव्यः इत्यर्थः। नाम अयं हलिः बलेन क्रष्टव्यः।
अग्रे च कथे कृष्टसमीकरणार्थं स्थूलकाष्ठं हलिः नाम कः तद् मूले व्याख्याता कथेन अस्ति खलु हलिशब्दस्य विवरणं कृष्टसमीकरणार्थमिति एवं किल नाम कृष्टं यत् क्षेत्रं तस्य समीकरणार्थं स्थूलकाष्ठविशेषः हलिः इत्युच्यते। अन्यत्तु विपय्यं विनेयं जेयं नाम एते अर्थाः यत्र विवक्षिताः न भवन्ति के मुञ्जकल्कहलयः एतान् अर्थान् विहाय तु अन्यत्र विपय्यं विनेयं जेयम् इति एते प्रत्ययाः भवन्ति। तत्र तु अचो यत् इत्यनेन यति सति एते प्रयोगाः सिद्ध्यन्ति यतः अत्र सर्वत्रापि अजन्ताः धातवः सन्ति इति कृत्वा सम्यक् इति एतावान् विशेषः एतत् सूत्रगतः भवति। समीचीनम्। इदानीम् अग्रे पश्यामः। सूत्रं भवति अग्रे प्रत्यपिभ्यां ग्रहेः। प्रत्यपिभ्याम् इति पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः द्विवचनान्तं भवति, ग्रहेः इति च इत्यपि पञ्चम्यन्तमेव भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। प्रतिश्च अपिश्च प्रत्यपि ताभ्यां प्रत्यपिभ्याम् इति विग्रहः अत्र द्रष्टव्यः। तत्र एतिस्तुषा ऋदृजुषः क्यप् इत्यतः क्यप् इत्येन वर्तते, धातोः प्रत्ययः परश्च इति च लभ्यते। तत्र सूत्रार्थः द्रष्टव्यः। प्रति अपि च अपि इति उपसर्गाभ्यां परतः ग्रह इति धातुः यदि भवति तर्हि तस्मात् क्यप् प्रत्ययः भवति। कथयति छन्दसीति व्याख्यातः मूले उक्तं खलु छन्दसीति वक्तव्यं वेदे इदं वक्तव्यम् इति भावः। व्याख्यातः कथयति वार्तिकमिदं वृत्तिकृता तु सूत्रे प्रक्षिप्तं। वृत्तिकारः तु सूत्रे एव प्रत्यपिभ्यां ग्रहेश्छन्दसि एवं रीत्या सूत्रं पठति इति भावः। एवं खलु प्रतिगृह्यम् अपिगृह्यम् इति उदाहरणद्वयं साध्यते। प्रतिगृह् क्यप् अत्र सम्प्रसारणं च भवति। एवं खलु ग्रहिजा वैव्यधिपष्टि इत्यादि सूत्रद्वारा रेफस्य ऋ इति सम्प्रसारणम् अतः प्रतिगृह्यम् अपिगृह्यम् इति रूपद्वयं भवति। एवं खलु व्याख्याता अग्रे कथयति ननु छान्दसस्य किमर्थम् इह उपन्यासः इत्यदाह लोके त्विति मूले लोके तु प्रतिग्राह्यम् अपिग्राह्यम् इति भवति। एवं खलु अतः प्रकृते तु क्यप् न भवति ण्यदेव भवति। अतः प्रतिग्राह्यम् अपिग्राह्यमिति रूपद्वयं कथयितु कामः अन्वाख्यातु कामः ग्रन्थकारः प्रकृते एतत् सूत्रं पठितवान्। यद्यपि छन्दसीति वक्तुमित्यनेन छन्दसः विषयः अयं भवति इति भावः। सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। प्रतिग्राह्यं नाम यस्य प्रतिग्रहणं कर्तव्यम्, अपिग्राह्यम् इत्येतस्य अर्थः द्रष्टव्यः। अथवा अपि इति उपसर्गपूर्वकस्य ग्रहधातोः इदं रूपं भवति। अर्थस्तु स एव नाम प्रतिग्रहणं कर्तव्यम् अपिग्रहणं कर्तव्यम्
अण्यतः भावार्थः कर्मार्थः वा अत्र भवति इति भावः। अण्यति सति सम्यक्। अग्रिमं सूत्रम् अधुना पठनीयं। सूत्रं भवति पदास्वैरी बाह्यपक्षेषु च इति। अत्र पदास्वैरिबाह्यपक्षेषु सप्तमी विभक्तेः बहुवचनान्तं भवति। च इति अव्ययपदं भवति। एतिस्तुषा सुहृदृषः क्यपित्यतः क्यपित्यनुवर्तते प्रत्यभिभ्यां ग्रहेश्छन्दसित्यतः ग्रहेः इत्यनुवर्तते धातोः प्रत्ययः परश्च इत्यादिकं च सर्वमत्र लभ्यते। एवं खलु। ततः सूत्रार्थः द्रष्टव्यः। मूले साक्षात् उदाहरणानि दत्तानि अस्माभिः अत्र वक्तव्यं। पद न तद् व्याख्याता द्रष्टव्यः। पद अस्वैरि बाह्या पक्ष्य एषु अर्थेषु ग्रहेः कुज् इत्यर्थः। प्रत्यभिभ्यां ग्रहेः इत्यतः ग्रहेः इत्यनुवर्तते खलु। अपि च पदं च स्वैरी च बाह्या च पक्षश्च पदास्वैरिबाह्या पक्ष्याः एवम् अत्र उदाह्रियते। तेषु नैव एवमत्र विगृह्यते, नाम इतरेतरयोगद्वन्द्वः भवति। तेषु पदास्वैरिबाह्यपक्ष्येषु एवं किल। ततः आम् अत्र एकमेकम् उदाहरणमादाय अधुना अग्रे पश्यामः। तत्र उदाह्रियते अवगृह्यं प्रगृह्यं पदम्। अत्र अव इति उपसर्गः स्वीकृतः, तस्मात् ग्रहधातोः तत्र क्यप् प्रत्ययः अत्र भवति। पदास्वैरिबाह्यपक्षेषु च इति। व्याख्याता कथयति यस्य पदस्य अवग्रहः क्रियते तत्पदम्। अवग्रहः विच्छेदः। एवं खलु। ह्यः अस्माकम् अवग्रहचर्चा प्रवृत्ता खलु। सोऽयं विच्छेदः इत्युच्यते। नैव एतत्तु अहं तत्त्वबोधिन्यां प्रविष्टः, क्षन्तव्यः। पुनः आगच्छामः बालमनोरमां प्रति। अवगृह्यं प्रगृह्यं वा पदमिति कथयति। समस्तपदस्य पदविच्छेदः अवग्रहः भवति। अग्रे च कथयति अप्रावेत्यादिपदम् इति शिरस्कम् अग्रहः प्रग्रहः इत्युच्यते। इति प्रातिशाख्ये प्रसिद्धं। परन्तु एषः तु प्रग्रहविषये कथयन् अस्ति। वयं तु अवग्रहविषये चर्चां कुर्वन्तः स्मः खलु। तद्विषये किम् उक्तं, समस्तपदस्य अवान्तरपदविच्छेदः अवग्रहः भवति। व्याख्याता तत्त्वबोधिन्यां पश्यन्तु, अवान्तरपदसंज्ञां सूचयितुं पदकाले किञ्चित् कालम् अवसानम् इत्युच्यते। इति अवग्रहः उच्यते। एवं खलु। अग्रे प्रगृह्यति शब्दः अपि साधितः खलु। कथयति ईदूदेद्विवचनं प्रगृह्यम् इति सूत्रोदाहरणं च प्रगृह्यम्। सूत्रोदाहरणं प्रगृह्यम् इति अत्र भवति इति भावः। नाम सूत्रात्मकम् उदाहरणम् अस्य सूत्रस्य उदाहरणं भवति इति भावः। कस्य? पदास्वैरिबाह्यपक्षेषु च। इदं प्रगृह्यं पदं वर्तते, अवगृह्यं पदं वर्तते। एवं खलु। अवग्रहः कर्तुं शक्यते यस्य पदस्य, अवगृहीतुं योग्यं यत् पदं तद् अवगृह्यम्। एवं खलु। इदानीम् अस्वैरि इत्यपि अस्ति खलु।
अस्वैरी परतन्त्रः इति कथयति। नाम यः स्वतन्त्रः न भवति, यस्य स्वैरः न भवति, परतन्त्रः यः भवति सः अस्वैरी इति भवति। एवं खलु? तत्र उदाह्रियते गृह्यकाः शुकाः, अर्थं च कथयति पञ्जरादिबन्धनेन परतन्त्रीकृताः इत्यर्थः। एवं खलु? पञ्जरेषु स्थाप्यन्ते, अतः एते शुकाः गृह्यकाः वर्तन्ते। गृहधातोः यकि सति गृह्यक, गृह्य इति शब्दः सिद्धः भवति खलु, ततः स्वार्थे कन् प्रत्ययः क्रियते वा इति द्रष्टव्यम्। यतः क्यपः तु य इत्येव अवशिष्यते। अनुकम्पायाम् इत्यनेन कन् प्रत्ययः अत्र ज्ञेयः, अनुकम्पिताः शुकाः, एवं रीत्या। अन्यथा यकि क्यपि सति तु गृह्य इत्येव खलु सिद्ध्यति खलु। बाह्यायाम् इत्युक्तम्, उदाह्रियते इति शेषः वक्तव्यः तत्र। ग्रामगृह्या सेना, ग्रामात् बहिर्भूता इत्यर्थः, बाह्यार्थः अत्र वर्तते। बाह्यपक्षेषु, पक्ष्यार्थः अस्ति खलु, अपक्ष्यम् इति न, पक्ष्यः इति अर्थः वर्तते। पदार्थे अस्वैर्यर्थे बाह्यार्थे पक्ष्यार्थे च, परन्तु ततः पूर्वं किं कथयति, स्त्रीलिङ्गनिर्देशात् पुंनपुंसकयोर्न। किं ग्रामगृह्या सेना, नाम पुल्लिङ्गे नपुंसकलिङ्गे वा अयं क्यप् न भवति। कुतः? बाह्या, बाह्य इति अर्थे ग्रहधातोः क्यप् न भवति इति भावः, नाम स्त्रीलिङ्गे पुल्लिङ्गे च। कुतः? बाह्या इति स्त्रीलिङ्गत्वेन निर्देशः कृतः वर्तते, अतः। सम्यक्। ततः अग्रे पक्षे भवः पक्ष्यः इत्युच्यते। तत्र पक्ष एतस्मात् तद् नाम तत्र भवः इत्येतस्मिन् अर्थे यत् प्रत्ययः भवति पक्षः इति उच्यते। दिगादि, तत्र भवः इत्येतस्मिन् अर्थे दिगादित्वादित्यनेन यत् भवति तद् मूले एव कथयन् अस्ति। कथयति आर्यैर्गृह्यते आर्यगृह्यः, तत्पक्षाश्रितः इत्यर्थः। अत्र उदाह्रियते आर्यगृह्यः, एवं खलु। तर्हि नाम आर्यैः स्वस्य पक्षे यः कृतः वर्तते सोऽयम् आर्यगृह्यः, तत्पक्षाश्रितः भवति इति अर्थस्तत्र उच्यते मूले। ते विषयाः सर्वेपि स्पष्टाः एव इति कृत्वा व्याख्यात्रा अत्र किमपि नोक्तम्। यत्र ईषद्विशेषः आसीत् तमेव विशेषम् एषः कथितवान्। सम्यक्। इदानीं सूत्रम् अग्रिमं वयं पठामः। विभाषा कृवृषोः इत्यस्ति। विभाषा इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। कृवृषोः, कृ च वृष च, कृवृषौ तयोः, कृवृषोः इति। सम्यक्। प्रकृते एतिस्तुषा स्मृदुरुषः क्यपित्यतः क्यपित्येन वर्तते, धातोः प्रत्ययः परश्च एतेषां च अधिकारः वर्तते। मूले तु शेषपूर्णेन सूत्रार्थः उक्तः, क्यप् स्यात्। कृवृषोः इति षष्ठी अस्ति, अतः किं कथयन् अस्ति व्याख्याता, पञ्चम्यर्थे षष्ठी। क्रियः ऋदन्तत्वात् नित्यं ण्यति प्राप्ते, वृषेः ऋदुपधत्वात् नित्यं क्यपि प्राप्ते च, ऋदुपधात् च क्लुचिते इति खलु पूर्वं पठितम्।
क्यव्विकल्पोऽयं पक्षे इति मूले उक्तं खलु। पक्षे अग्रे ऋहलोर्णेत् इति वक्ष्यते। तत्रादौ रूपाणि साधितानि खलु। कृत्यं, वृष्यम्, एवं खलु। कृधातोः क्यपि सति कृत्यं, वृषधातोः क्यपि सति कृत्यं। पक्षे तु कार्यं वर्षम् इत्यादीनि उदाहरणानि अग्रिमे सूत्रे पठिष्यन्ते। अस्मिन् सूत्रे एतावानेव विशेषः भवति। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। व्याख्यात्रा तत्र उक्तं खलु क्यवभावपक्षे विशेषो वक्ष्यते। आम्, ऋहलोर्णेत् इत्यतः आरभ्य वयम् अग्रे पठिष्यामः। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च कृदन्ते कृत्यप्रकरणस्यास्य सप्तम एष पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।